श्री शिव पञ्चाक्षर नक्षत्रमाला श्रीशिवपञ्चाक्षरनक्षत्रमालास्तोत्रम् श्रीमदात्मने गुणैकसिन्धवे नमः शिवाय धामलेशधूतकोकबन्धवे नमः शिवाय नामशेषितानमद्बान्धवे नमः शिवाय पामरेतरप्रधानबन्धवे नमः शिवाय कालभीतविप्रबालपालते नमः शिवाय शूलभिन्नदुष्टदक्षफालते नमः शिवाय मूलकारणाय कालकाल नमः शिवाय पालयाधुना नमः शिवाय इष्टवस्तुमुख्यदानहेतवे नमः शिवाय दुष्टदैत्यवंशधूमकेतवे नमः शिवाय सृष्टिरक्षणाय धर्मसेतवे नमः शिवाय अष्टमूर्तये वृषेन्द्रकेतवे नमः शिवाय आपदद्रिभेदटङ्कहस्तते नमः शिवाय पापहारिदिव्यसिन्धुमस्तते नमः शिवाय पापदारिणे लसन्नमस्तते नमः शिवाय शापदोषखण्डनप्रशस्तते नमः शिवाय व्योमकेशदिव्यभव्यरूपते नमः शिवाय हेममेधिनीधरेन्द्रचापते नमः शिवाय नाम मात्र दग्ध नाममात्रदग्धसर्वपापते नमः शिवाय हृद्धुरापते नमः शिवाय ब्रह्ममस्तकावलीनिबद्धते नमः शिवाय जिह्वगेन्द्रकुण्डलप्रसिद्धते नमः शिवाय ब्रह्मणे प्रणीतवेदपद्धते नमः शिवाय जिह्कालदेहदत्तपद्धते नमः शिवाय कामनाशनाय शुद्धकर्मणे नमः शिवाय सामगानजाय नमः शिवाय हेमकान्तिचाकचक्यवर्मणि नमः शिवाय सामजासुराङ्गलब्धचर्मणि नमः शिवाय जन्म मृत्युघोरदुःखहारिणे नमः शिवाय चिन्मयैकरूपदेहधारिणे नमः शिवाय मन्मनोरथावपूर्तिकारिणे नमः शिवाय सन्मनोगताय कामवैरिणे नमः शिवाय यक्षराजबन्धवेदयालवे नमः शिवाय दक्षपाणिशोभिकाञ्चनालवे नमः शिवाय पक्षिराजवाहहृच्छयालवे नमः शिवाय अक्षिफालवेद नमः शिवाय नमः शिवाय अक्षरात्मने न मद्भिडौ जसे नमः शिवाय दीक्षितप्रकाशितात्मतेजसे नमः शिवाय उक्षराजवाहते सताङ्गते नमः शिवाय राजताचलेन्द्रसानुवासिने नमः शिवाय राजमाननित्यमन्दहासिने नमः शिवाय राजकोरकावतंसभासिने नमः शिवाय राजराजमित्तत्राप्रकाशिने नमः शिवाय दीनमानवालिकामधेनवे वे नमः शिवाय सूनबानदाहकृत्कृशान नमः शिवाय स्वानुरागभक्तरत्नसानवे नमः शिवाय दानवान्धकारचण्डभानवे नमः शिवाय सर्वमङ्गलाकुचाग्रशायिने नमः शिवाय सर्वदेवतागणातिशायिने नमः शिवाय पूर्वदेवनाशसंविधायिने नमः शिवाय सर्वमन्मनोजभङ्गदायिने नमः शिवाय स्तोकभक्ति भक्तपोषि नम शिवायंदसार वर्षिभाषि शिवाय बिल्वदानिषिणे तो नम शिवाय नैक जन्म पाप शोषिने नम शिवाय सर्वजीवरक्षणैकशीलिने नमः शिवाय पार्वतीप्रियाय भक्तपालिने नमः शिवाय दुर्विदग्धदैत्यसैन्यधारिणे नमः शिवाय शर्वरीषधारिणे कपालिने नमः शिवाय पाहि मामु नमः शिवाय देहि मे वरंसितादृगेहते नमः शिवाय मोहितर्षिकामिनीसमूह समूहते नमः शिवाय स्वेहितप्रसन्नकामदोहते नमः शिवाय मङ्गलप्रदाय गोतुरङ्गते नमः शिवाय गङ्गयातरङ्गितोत्तमाङ्गते नमः शिवाय सङ्गरप्रवृत्तवैरिभङ्गते नमः शिवाय अङ्गजारये करेकुरङ्गते नमः शिवाय ईहितक्षणप्रदानहेतवे नमः शिवाय आहिताग्निपालकोक्षकेतवे नमः शिवाय देहकान्तिधूतरौप्यधातवे नमः शिवाय गोह दुख पुंज धूम के तवे नम शिवाय त्रक्ष दीन सत्कृपा कटाक्ष ते नम शिवाय दक्ष सप्त तंतु नाश दक्षते नमः नम शिवाय रुक्ष राज भानु पाव काक्ष ते नम शिवाय रक्ष प्रपन्न मात्र रक्ष ते शिवाय न्यङ्कुपानये शिवङ्कराय ते नमः शिवाय सङ्कटाब्धितीर्णकिङ्कराय ते नमः शिवाय पङ्कभीषिताभयङ्कराय ते नमः शिवाय पङ्कजासनाय शङ्कराय ते नमः शिवाय कर्मपाशनाशनीलकण्ठ ते नमः शिवाय शर्मदाय नर्यभस्मकण्ठते नमः शिवाय निर्ममर्षिसेवितोपकण्ठते नमः शिवाय कुर्महेन तीर्णमद्विकुण्ठते नमः शिवाय विष्टपाधिपाय नम्रविष्णवे नमः शिवाय शिष्टविप्रहृद्गुहाचरिष्णवे नमः शिवाय इष्टवस्तु नित्यतुष्टजिष्णवे नमः शिवाय कष्टनाशनाय लोकजिष्णवे नमः शिवाय अप्रमेयदिव्यसुप्रभावते नमः शिवाय सत्प्रपन्नरक्षणस्वभावते नमः शिवाय स्वप्रकाशनिस्तुलानुभावते नमः शिवाय विप्रडिम्भदर्शिताद्रभावते नमः शिवाय सेवकाय मे मृडप्रसीदते नमः शिवाय भावलभ्यतावकप्रसादते नमः शिवाय पावकाक्षदेवपूज्यपादते नमः शिवाय तव काङ्घ्रिभक्तदत्तमोदते नमः शिवाय भुक्तिमुक्तिदिव्यभोगदायिने नमः शिवाय शक्तिकल्पितप्रपञ्चभागिने नमः शिवाय भक्तसङ्कटापहारयोगिने नमः शिवाय सरोजयोगिने नमः शिवाय अन्तकान्तकाय पापहारिणि नमः शिवाय शन्तमाय चर्मधारिणे नमः शिवाय सन्तताश्रितव्यधाविदारिणि नमः शिवाय जन्तुजातनित्यसौख्यकारिणि नमः शिवाय शूलिने नमो नमः कपालिने नमः शिवाय पालिने विरिञ्चि मुण्डमालिने नमः शिवाय लीलिने विशेषरुण्डमालिने नमः शिवाय शीलीने नमः प्रपुण्यक्षालिने नमः शिवाय शिवपञ्चाक्षरमुद्रां चतुष्पदौल्लासपद्यमणिघटितां नक्षत्र त्रमालिकामिह ददुपकण्ठं नरो भवेत्सोमः इति श्रीशिवपञ्चाक्षरनक्षत्रमालास्तोत्रम्